Moodle Madhye Forums and Assignments Iti Spoken Tutorial Prati Swagatam. Pathesmin Vayam Forum Itetesham Prakarani Charchaye Forum Katham Yojaniyam Apicha Assignments Katham Rachaniyam Iti Jnasyamaha. Pathasyasya Dhunyankanayaham Ubuntu Linux OS 16.04 XAMPP 5.6.30 द्वारा प्राप्तानि अपाचे, MariaDB, तथा PHP, Moodle 3.3 अपिच Firefox Web Browser इतीमानि उपयुञ्जे. भवदभीष्टम् यत् किमपि Web Browser उपयोक्तुम् अर्हन्ति भवन्तः, तथापि Internet Explorer न उपयोक्तव्यम् यतो हि तत् सम्यक् डिस्प्ले न करोति. भवताम साइट एडमिनिस्ट्रेटर भवन्तम टीचर रूपेण नामांकनं कृत्वा न्यूनातिन्यूनं एकं कोर्स भवद्भ्यः असाइन कृतवान् स्यात्. भवताम कोर्स इत्यस्मै कोर्स मटेरियल भवन्तः अपलोड कृतवन्तः इति भावयामि. न चेत् तत्संबद्धान मूडल पाठान अस्मिन् जालपुटे पश्यन्तु. पाठस्यास्य अभ्यासाय भवताम कोर्स इत्यस्मै भवन्तः छात्रां संयोजयेयुः. छात्राणां संयोजन विषयं ज्ञातं यूजर्स इन मूडल इति ट्यूटोरियल पश्यन्तु. अहं तावदेव मम कोर्स मध्ये प्रिया सिन्हा इति माम स्टूडेंट रूपेण संयोजितवान अस्मि. ब्राउजर प्रति आगच्छन्तु. टीचर लॉगिन उपयुज्य मूडल साइट मध्ये लॉगिन कुर्वन्तु. वामपार्श्वस्य नेविगेशन मेन्यू मध्ये कैलकुलस कोर्स नुदन्तु. वयं पूर्वं कानिचन कोर्स मटेरियल तथा अनाउंसमेंट इति मानि संयोजितवन्तः इति स्मरन्तु. अधुना फोरम नाम किमिति जानामा. अध्यापकाः छात्राश्च परस्परं चर्चां विचारविनिमयं च कर्तुं फोरम उपयोक्तुम् अर्हन्ति. परन्तु उद्घोषणाः अध्यापकाः एव पोस्ट कुर्वन्ति. सर्वे सदस्याः गाइडलाइंस अनुसरन्ति इति अध्यापकाः आसाम चर्चाणां विचारणं कुर्वन्ति. अधुना फोरम इत्यस्य संयोजनं कथम् इति पश्याम. मूडल पृष्ठं गच्छन्तु. उपरि दक्षिणपार्श्वे गियर आइकन नुत्वा टर्न एडिटिंग ऑन इति इदं नुदन्तु. अधः दक्षिणपार्श्वस्थं ऐड एन एक्टिविटी और रिसोर्स लिंक नुदन्तु. अधः स्क्रॉल कृत्वा एक्टिविटी चूजर मध्ये फोरम नुदन्तु. एक्टिविटी चूजर इत्यस्य अधस्तात् ऐड गण्डं नुदन्तु. कोर्स पेज मध्ये फोरम इत्यस्मै फोरम नेम एकम लिंक इव दृश्यते. अहमत्र इंटरेस्टिंग वेब रिसोर्सेस ऑन इवोल्यूट्स एंड इन्वोल्यूट्स इति टंकयामि. फोरम इत्यस्य उद्देश्यं विद्यार्थिभ्यः निवेदयितुं डिस्क्रिप्शन इतीदं उपयोक्तुं शक्नुमः. अहमत्र यथादर्शितं तथा टेक्स्ट टंकयामि. टेक्स्ट एरिया इत्यस्य अधः डिस्प्ले डिस्क्रिप्शन ऑन कोर्स पेज चेकबॉक्स नुदन्तु. अग्रिमविकल्पः फोरम टाइप वर्तते. उत्सर्गतया स्टैंडर्ड फोरम फॉर जनरल यूज चितं वर्तते. मूडल मध्ये पंच प्रकाराणां फोरम्स सन्ति. फोरम इत्यस्य प्रकाराणां विषयं पठितुं ड्रॉप डाउन इत्यस्य पार्श्वे हेल्प आइकन नुदन्तु. भवतः आवश्यकतामनुसृत्य भवन्तः फोरम टाइप इतीदं चेतुं शक्नुवन्ति. अहं स्टैंडर्ड फोरम डिस्प्लेड इन ए ब्लॉग लाइक फॉर्मेट इतीदं चिनोमि. अधः स्क्रॉल कृत्वा पृष्ठस्य अधः सेव एंड डिस्प्ले गण्डं नुदन्तु. वयं नूतन पृष्ठम् आगतवन्तः. अत्र ऐड ए न्यू टॉपिक गण्डं नुदन्तु. अहं सब्जेक्ट तथा मेसेज इति मे अत्र यथादर्शितं तथा टंकयामि. अन्ये विकल्पाः अनाउंसमेंट विकल्पानि वा वर्तन्ते. अधः स्क्रॉल कृत्वा पृष्ठस्य अधः पोस्ट टू फोरम गण्डं नुदन्तु. अस्य यशसः सन्देशः दृश्यते. अयम् सन्देशः वदन्नस्ति यत् पोस्ट इत्यस्य लेखकाः 30 निमेषपर्यन्तम् एडिट कर्तुं शक्नुवन्ति. परन्तु इदं टीचर ये न सन्ति तेभ्यः अन्वयः भवति.
कोर्स रचयिता परिवर्तयिता च ये अध्यापकाः सन्ति ते यत्किमपि पोस्ट यदा इच्छति तदा एडिट वा डिलीट वा कर्तुं शक्नुवन्ति अहम् अधुना स्टूडेंट प्रिया सिन्हा इति लॉगिन करोमि एवं क्रियते चेत् छात्राय फोरम कथं दृश्यते इति वयं दृष्टुं शक्नुमः चर्चाः दृष्टुं रिसोर्सेस आवल्यां फोरम नाम अनुगन्तु स्टूडेंट रूपेण अहम् एड ए न्यू टॉपिक अथवा डिस्कस दिस टॉपिक इति इदं चेतुं शक्नोमि अधस्तात् दक्षिणपार्श्वे विद्यमानं डिस्कस दिस टॉपिक लिंक नुदामि पश्चात् रिप्ले लिंक नुदन्तु अत्र यथा दर्शितं तथा अहम् एकं कमेंट संयोजयामि अधः स्क्रॉल कृत्वा पृष्ठस्य अधः पोस्ट टू फोरम गण्डं नुदन्तु अस्य थ्रेड इत्यस्य अन्ते कमेंट संयोजितमिति भवन्तः दृष्टुं शक्नुवन्ति अधुना छात्रेण पोस्ट कृतं कमेंट दृष्टुं अहम् टीचर रेबेका भूत्वा लॉगिन करोमि फोरम इत्यस्य नाम्नः उपरि नुदन्तु अत्र चर्चायै वन रिप्ले सो फार वर्तते इति वयं दृष्टुं शक्नुमः अधस्तात् दक्षिणपार्श्वस्थं डिस्कस दिस टॉपिक लिंक नुत्वा इमं संदेशं दृष्टुं शक्यम् अत्र स्प्लिट इत्यन्यः विकल्पोऽस्ति रिप्ले इत्यस्मै अन्य चर्चायाः आवश्यकता अस्ति इति चिन्ता अस्ति चेत् टीचर चर्चां विभाजितुं शक्नोति चर्चायाः विभाजनकाले नूतन चर्चा रच्यते नूतन चर्चां तथा थ्रेड मध्यस्थानि पोस्ट इति मानि नूतन चर्चायाः थ्रेड इत्यस्मै स्थानान्तरं जायते अतः तत् तथैव त्यजामि वयं कैलकुलस कोर्स प्रति गच्छाम वयम् अधुना असाइनमेंट रचयितुं जानाम मूडल मध्ये पाठनियोजनानि आनलाइन मध्ये संयोजितुं शक्यम् इदं कर्गजं रक्षति पाठनियोजनार्थं ऑडियो वीडियो पावरपॉइंट प्रेजेंटेशन इत्यादि संयोजितुं शक्यम् अध्यापकः ब्लाइंड मार्किंग विकल्पद्वारा छात्रेभ्यः विना पक्षपातं ग्रेड दातुं शक्नोति अधुना ब्राउजर प्रति आगच्छाम अधिकानि रिसोर्स संयोजितुं टर्न एडिटिंग ऑन इति इदं नुदन्तु बेसिक कैलकुलस विभागस्य अधः दक्षिणपार्श्वे ऐड एन एक्टिविटी और रिसोर्स लिंक नुदन्तु नूतनं पाठनियोजनं दातुं आवल्यां असाइनमेंट उपरि डबल क्लिक कुर्वन्तु अत्र यथा दर्शितं तथाहं पाठनियोजनाय एकं नाम ददामि पश्चात् पाठनियोजनस्य विवरणं दत्त्वा छात्रेभ्यः किं प्रत्यर्पणीयमिति सूचयन्तु इदमेकं सरलं फॉर्मेट कृतं टेक्स्ट एडिटर वर्तते अत्र भवन्तः डबल इमेज इत्यादीन् संयोजितुं शक्नुवन्ति मयात्र टङ्कितं टेक्स्ट इति इदं भवन्तः असाइनमेंट resource.odt संचिकायाः कॉपी कर्तुं शक्नुवन्ति इदं ट्यूटोरियल मध्ये कोड फाइल्स पर्चन्याम् उपलभ्यते अवेलेबिलिटी विभागं दृष्टुं अधः स्क्रॉल कुर्वन्तु पश्चात् सबमिशन कर्तुं आरभमाणं दिनकालौ सूचयामः Enable box चेक जातमिति दृढीकुर्वन्तु दिनांकं चेतुं भवन्तः कैलेंडर आइकन अपि उपयोक्तुं शक्नुवन्ति अहमत्र तत् 25 नवंबर 2018 इति ददामि पश्चात् ड्यू डेट इति इदं 15 डिसेंबर 2018 इति ददामि कट ऑफ डेट अपि च रिमाइंड मी टू ग्रेड बाय डेट इमं विकल्पो ज्ञातुं हेल्प नुदन्तु आवश्यकं चेत् तौ सेट कुर्वन्तु न चेत् निष्क्रियौ कुर्वन्तु अहं तु निष्क्रियौ करोमि ऑलवेज शो डिस्क्रिप्शन चेकबॉक्स अनचेक कुर्वन्तु इदं फील्ड सक्रियमस्ति चेत् अलाउ सबमिशन्स फ्रॉम डेट मध्ये दिनांकात् प्रागेव छात्राः पाठनियोजन विवरणं दृष्टुं शक्नुवन्ति अग्रिमः सबमिशन टाइप्स विभागः वर्तते छात्रेभ्यः ऑनलाइन टेक्स्ट सबमिट करणीयं वा संचिका अपलोड करणीया वा इत्यत्र निश्चिन्वन्तु अहम् ऑनलाइन टेक्स्ट तथा फाइल सबमिशन्स द्वेपि चिनोमि भवताम् आवश्यकतानुसारेण एकं वा द्वे वा भवन्तः चेतुं शक्नुवन्ति अहं वर्ड लिमिट इतीदं सक्रियं करोमि अत्र 1000 इति वदामि
प्रत्येकेन छात्रेण अपलोड क्रियमाणानां सञ्चिकानां संख्यापि भवद्भिः सूचितुमर्हति तथा च सञ्चिकायाः गरिष्ठपरिमाणं तथा अस्माभिः स्वीक्रियमाणं फाइल टाइप च सूचितुमर्हति कृपया अवलोक्यताम् एडमिन द्वारा सेट कृतं सञ्चिकायाः गरिष्ठपरिमाणं इदं अतिक्रमति इदमत्र 128 MB वर्तते एक्सेप्टेड फाइल टाइप्स अग्रे विद्यमानं हेल्प आइकन नुदन्तु अत्र अनेन फील्ड द्वारा स्वीक्रियमाणानां फाइल टाइप्स विषयं पठितुं शक्यते अहमत्र .pdf .docx .doc इति टङ्कयामि फीडबैक टाइप्स तथा सबमिशन सेटिंग्स अनयोः अतः फील्ड्स पुनः पश्यन्तु भवताम् आवश्यकतानुसारेण तान् सक्रियं निष्क्रियं वा कर्तुं शक्नुवन्ति अहं सेटिंग्स इतीमानि एवं चितवान् अस्मि अधुना अधः स्क्रोल कुर्वन्तु ग्रेड विभागस्य विस्तारणाय तन्नुदन्तु उत्सर्गतया मैक्सिमम ग्रेड 100 वर्तते एतद्वयं तथैव स्थापयामः पश्चात् ग्रेड 2 पास इति इदमहं 40 इति ददामि ब्लाइंड मार्किंग इति इदं यस करोमि मूल्यमापकेभ्यः इदं छात्राणां परिचयं प्रच्छन्नीकरोति अतः अधुना अध्यापकाय कः छात्रः किं पाठनियोजनं स्वीकृतवान् इति न जानाति मूल्यांकने पक्षपाताय इदं अवकाशं न कल्पयति कृपया अवलोक्यताम् यत् किमपि सेटिंग जाते सति अस्मै पाठनियोजनाय ब्लाइंड मार्किंग सेटिंग परिवर्तनम् आवश्यकम् अत्र असाइनमेंट संबद्धानि कानिचन सेटिंग्स सन्ति तान् भवन्तः स्वतः अधिगच्छन्तु अधुना अधः स्क्रोल कृत्वा सेव एंड डिस्प्ले गण्डं नुदन्तु अत्र पाठनियोजन संबद्धाः कानिचन स्टैटिस्टिक्स व्यू ऑल सबमिशंस अपि च ग्रेड लिंक दृष्टुं शक्नुवन्ति अनेन वयं पाठस्यान्तम् आगतवन्तः संक्षेपेण पाठेऽस्मिन् वयं फोरम्स इत्येतेषां प्रकाराणि फोरम इत्यस्य संयोजनं कथमिति तथा असाइनमेंट रचना कथमिति च ज्ञातवन्तः अत्र भवद्भ्यः एकं पाठनियोजनमस्ति पूर्वरचिताय फोरम डिस्कशन इत्यस्मै रिप्लै संयोजयन्तु अस्य रिप्लै इत्यस्यानन्तरं संभाषणं विभजयन्तु केवलं ऑनलाइन टेक्स्ट सबमिशन स्वीक्रियमाणं एकं असाइनमेंट रचयन्तु विवरणार्थं ट्यूटोरियल मध्ये असाइनमेंट पर्चनीं पश्यन्तु स्पोकन ट्यूटोरियल विषये अधिकविवरणं प्राप्तुं लिंक मध्यस्थं चलच्चित्रं पश्यन्तु उत्तमं बैंडविड्थ नास्ति चेत् अवचित्यापि दृष्टुं शक्यते तत् स्पोकन ट्यूटोरियल प्रकल्पगणः कार्यशालां चालयति अपि च अन्तर्जालीय परीक्षायां उत्तीर्णेभ्यः प्रमाणपत्रं च यच्छति अधिकविवरणं प्राप्तुं अधस्तनपर्चन्ने लिखन्तु अस्मिन् फोरम मध्ये भवतां प्रश्नान् समयेन सह पोस्ट कुर्वन्तु स्पोकन ट्यूटोरियल प्रकल्पः NMEICT MHRD द्वारा भारत सर्वकारस्य अनुदानं प्राप्तवान् अस्ति अधिकविवरणार्थं पर्चनीं पश्यन्तु पाठस्यास्य अनुवादकः प्रवाचकश्च श्रीनवीनभट्टः उप्पिनपट्टणम् धन्यवादाः